ॐ अस्य श्री गोपाल शतनाम स्तोत्रस्य नारद ऋषिः अनुष्टुप छन्दः श्री गोपालः परमात्मा देवता श्री गोपाल प्रीत्यर्थे शतनाम पाठे विनियोगः। ओम गोपालो गोपतिर्गुप्ता गोविंदो गोकुल प्रियः गंभीरो गगनो गोपी प्राण प्राण धारकः पतितानंदनो नंदी नंदीशः कंससूदनः नारायणो नरत्राता नरकार्णवतारकः नवनीत प्रियो नेता नवीन घनसुंदरः नवबालक वात्सल्यो ललितानंद तत्परः पुरुषार्थ प्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथः कैवल्य सुखदायकः कदम्ब कुसुमावेशी कदम्ब वनमन्दिरः कादम्बी विमदामोद गुर्ण लोचन पंकजः कामी कांत कलानंदी कांतः काम निधिः कविः कौमोदकी गदापाणिः कविन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः सुखसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालुः करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्द निषेवितः सर्वज्ञः सर्वदोदाता सर्वपाप विनाशनः सर्वह्लादकरः सर्वः सर्ववेद विदां प्रभुः वेदांत विद्य वेदात्मा वेद प्राण करो विभुः विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववंदितः विश्वेशः शमनस्त्राता विश्वेश्वरः सुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः दरा सुखप्रदो धाता दुर्धरान्त करो धरः रमानाथो रमानंदो रसज्ञो हृदयास्पदः रसिको रसिदो रासी रासानंद करो रसः राधिका राधितो राधा प्राणेशः प्रेम सागरः नाम्नां शतं समासेन तव स्नेहात् प्रकाशितम् अप्रकाश्यमिमं मन्त्रं गोपनीयं प्रयत्नतः यस्य तस्यैक पठनात् सर्वविद्या निधिर्भवेद् पूजयित्वा दयानाथं ततः स्तोत्र मुदीरयेद् पठनाद्देव देवेशि भोगमुक्त फलं लभेद् सर्वपाप विनिर्मुक्तः सर्वदेवाधिपो भवेद् जपलक्षेण सिद्धं स्यात् सत्यं सत्यं न संशयः किमुक्ते नैव बहुना विष्णुतुल्यो भवेन्नरः श्री हरगौरी संवादे श्री गोपाल शतनाम स्तोत्रम् सम्पूर्णम्।